नमस्कार मित्राणि, शुभसन्ध्या। सम्प्रति वयं CPT परीक्षानिमित्तं यत् संस्कृतपाठ्यक्रमः अस्ति तस्य सम्पूर्णं सारांशं वयम् एकस्मिन् वीडियो मध्ये एव पश्यामः। अत्र वयं चर्चां कुर्मः संस्कृतभाषायाः उद्देश्यं, पुनश्च महत्त्वं विषये अपि चर्चां कुर्मः। संस्कृतशिक्षणस्य किम् उद्देश्यम् अस्ति तदपि जानीमः। पुनश्च संस्कृतपाठनाय यानि यानि चत्वारि कौशलानि सन्ति तस्मिन् विषये अपि सामान्यचर्चा भविष्यति। पद्धतीनां विषये चर्चा भविष्यति। सामान्यरूपेण व्याकरणसन्दर्भे, पुनश्च संस्कृतकवीनां संस्कृतक्षेत्रयोगदानम्, एतेषु सर्वेषु विषयेषु वयं सूक्ष्मरूपेण स्पर्शं कृत्वा अद्यतनकक्षां समाप्तं कुर्मः। तर्हि इदानीं पर्यन्तं ये मित्राणि परीक्षानिमित्तं तथा प्रस्तुतः न आसन् अथवा सिद्धतां न कृतवन्तः, तेषां कृते भवन्तः एतद् वीडियो लिङ्क् दत्त्वा तेषामपि सहायतां कुर्वन्तु। तर्हि सम्प्रति प्रारम्भं कुर्मः। प्रारम्भिकसमये पश्यामः शिक्षणस्य कानि कानि उद्देश्यानि सन्ति। शिक्षणस्य उद्देश्यत्रयं भवति। एकं भवति दिशा, पुनश्च व्यवस्था, अग्रे अस्ति क्रिया। अग्रे संस्कृतशिक्षणस्य अपि तथैव उद्देश्यत्रयं भवति। प्रत्येकविषये शिक्षणस्य उद्देश्यत्रयं भवति। प्रथमं भवति ज्ञानात्मकपक्षः भवति, भावात्मकपक्षः भवति, पुनश्च मनोगत्यात्मकपक्षः भवति। मनोगत्यात्मक इति कुत्रचित् भवति, कुत्रचित् कौशलात्मक इति भवति। अतः संस्कृतशिक्षणस्य लक्ष्यत्रयं भवति। अत्र प्रारम्भिकसमये पश्यामः ज्ञानात्मकपक्षे के कानि कानि सोपानानि सन्ति। ज्ञानात्मक अर्थात् छात्रस्य ज्ञानस्य वृद्धिकरणम् इति। ज्ञानात्मकपक्षे षड्पक्षाः सन्ति, अत्र सोपानानि सन्ति। ज्ञानं, प्रारम्भिकसमये ज्ञानं, द्वितीय बोधः, अग्रे प्रयोगः, संश्लेषणात्मक, विश्लेषणात्मक, मूल्याङ्कनम्। एवं प्रकारेण ज्ञानात्मकपक्षस्य षड्पक्षाः सन्ति, षड् सोपानानि सन्ति। तथैव द्वितीयबिन्दुमध्ये भावात्मकपक्षे अपि तथैव षड् सोपानानि सन्ति। ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था इति। येषां कृते एतत् किञ्चित् बोधने कष्टदायकं भवति ते एतस्य विस्तृतवीडियोम् अस्ति ऐ बटन् मध्ये, तत्र गत्वा भवन्तः द्रष्टुम् एतत् अर्हन्ति। तत्र ज्ञानात्मकपक्षे इत्युक्ते किं, प्रत्येकस्य सोपानानां विषये अपि तत्र विस्तृतरूपेण चर्चा अस्ति। अग्रे अस्ति मनोगत्यात्मकपक्षः अथवा कौशलात्मकपक्षः इति। बहुषु स्थानेषु मनोगत्यात्मकपक्षः इति लिखितं भवति, अतः मनोगत्यात्मकं लिखितवान्। केवलम् ओडिशासर्वकारस्य पक्षतः यत् पुस्तकं प्रकाशितं भवति माध्यमिकसंस्कृतछात्राणां कृते, तत्रैव कौशलात्मकम् इति लिखितम् अस्ति। एतत् सम्पूर्ण वीडियो विभिन्नसंस्कृतशिक्षणपुस्तकम् आधृत्य, पुनश्च ओडिशासर्वकारपक्षतः यत् पुस्तकं प्रकाशितं भवति माध्यमिकसंस्कृतशिक्षणपद्धतिविषये, उभयपुस्तकम् आधारीकृत्य एव अत्र चर्चाम् अहं करोमि। तत् पुस्तकम् अपि बहुजनाः उक्तवन्तः प्रेषयन्तु इति, किन्तु इदानीं सर्वेषां कृते पुस्तकं PDF रूपेण प्रेषणम् अपि कदाचित् कष्टदायकं भवति। तथापि पुस्तकं ये प्राप्तुम् इच्छन्ति ते डिस्क्रिप्षन् मध्ये मम सङ्ख्या अस्ति, तत्र वाट्सप् कुर्वन्तु। तेषां कृते सम्भवति चेत् अहं सम्पूर्णपुस्तकं संस्कृतशिक्षणपद्धतिसन्दर्भे ओडिशासर्वकारपक्षतः यत् पुस्तकम् अस्ति तत् PDF प्रेषयिष्यामि। अस्तु, इदानीं वयं विषयं प्रति आगच्छामः। मनोगत्यात्मकपक्षे अपि षड् सोपानानि सन्ति। यत्र उद्दीपनं, कार्यकरणं, नियन्त्रणं, समयोजनं, स्वाभाविकरणं, पुनश्च स्वभावपरिवर्तनम्। एवं प्रकारेण षड् सोपानानि सन्ति एव। अग्रे पश्यामः संस्कृतभाषायाः महत्त्वविषये। यतोहि भवन्तः सर्वे अपि संस्कृतछात्राः, पुनः संस्कृतं संस्कृतेन अपि पठितुम् अत्र सर्वे समर्थाः सन्ति। अतः भवन्तः महत्त्वं तु जानन्ति एव, विषयेऽस्मिन् अधिकम् अहं न वदामि। संस्कृते 4 वेदाः सन्ति, पुनश्च वेदः एव अस्माकं संस्कृतसाहित्यसंसारस्य आदिवाङ्मयः भवति। तत्र 4 वेदाः भवन्ति: ऋग्वेदः, सामवेदः, यजुर्वेदः, अथर्ववेदः। अत्र ऋग्वेदः भवति प्रथमसाहित्यग्रन्थः इति वक्तुं शक्नुमः। पुनश्च यत् यजुर्वेदः अस्ति तद्भवति प्रथमगद्यसाहित्यं। कदाचित् प्रश्नः भवितुम् अर्हति, आदिवाङ्मयः कः, तत्र ऋग्वेदः इति अथवा वेदः लिखितुं शक्नुमः। आदिकाव्यम् इति किं, तत्र वयं रामायणम् इति लिखितुं शक्नुमः। संस्कृतभाषा यत् प्राचीनरूपं भवति तद् भवति छन्दः इति। पुनश्च संस्कृतभाषायाः महत्त्वं पुराकाले अपि आसीत्। तदापि संस्कृतसाहित्यस्य महाकविः कालिदासः कुमारसम्भवकाव्ये भारतस्य भौगोलिकस्थितिमेव वर्णनं करोति। हिमालयपर्वतस्य तत्र वर्णनं करोति। हिमालयपर्वतः अस्माकं भौगोलिकस्थितिम् अस्ति। अतः संस्कृतसाहित्यम् अत्यन्तं समृद्धं।
पुनश्च संस्कृतभाषा अस्माकं सर्वासां भारतीयभाषाणामपि जननी अस्ति। अस्माकम् उत्कलभाषायामपि प्रायतः 80% शब्दाः संस्कृतभाषातः सन्ति। पुनश्च संस्कृतभाषायां वसुधैव कुटुम्बकम् इति भावना अस्ति। यादृशं चिन्तनम् अन्यभाषासु नास्ति। सर्वे भवन्तु सुखिनः तादृशमपि चिन्तनं वर्तते अस्माकं संस्कृतभाषायाम्। एतादृशं चिन्तनानि अन्यभाषासु न दृश्यते। अतः संस्कृतभाषा अन्यभाषा अपेक्षया अत्यन्तं समृद्धा भाषा भवति अस्माकं कृते। अग्रे पुनः पश्यामः, अस्माकम् उत्कलप्रदेशे संस्कृतस्य का स्थितिः अस्ति एतस्मिन् विषये अपि सामान्यरूपेण चर्चां कुर्मः। पश्यन्तु, उत्कलप्रदेशे प्रारम्भिकसमये सदाशिवपरिसरे केन्द्रीयसंस्कृतविश्वविद्यालय सदाशिवपरिसरे 1980 तमवर्षे शिक्षाशास्त्रिविभागस्य आरम्भः भवति। वर्षानुगुणं गच्छामः। अनन्तरं 1981 तमवर्षे जगन्नाथविश्वविद्यालयस्य आरम्भः भवति। ततः पूर्वं उत्कलप्रदेशे केवलं सदाशिवपरिसरः आसीत्, अन्यसंस्कृतविश्वविद्यालयः न आसीत्। अन्य सामान्यविश्वविद्यालयेषु संस्कृतविभागः आसीत्, किन्तु संस्कृताय एकः विश्वविद्यालयः न आसीत्। अतः 1981 तमवर्षे एव जगन्नाथविश्वविद्यालयस्य निर्माणं भवति। एतस्य उद्घाटनं तदानीन्तन उत्कलप्रदेशस्य मुख्यमन्त्री जानकीवल्लभपट्टनायक महोदय करोति। पुनश्च अनन्तरम् आगच्छामः 2010 वर्षं प्रति। अत्र किं भवति, NCF 2005 पुनश्च RTE 2009 एतयोः आदेशस्य अनुपालनं कृत्वा ओडिशाप्रदेशे षष्ठीकक्षातः एव अनिवार्यरूपेण तत्र संस्कृतशिक्षायाः आरम्भः अभवत्। ततः पूर्वं केवलम् अष्टमीकक्षामध्ये एव संस्कृतम् अनिवार्यविषयः आसीत्। अनन्तरं नवमी दशमी कक्षामध्ये वैकल्पिकविषयः आसीत्। किन्तु अत्र सर्वकारस्य अर्थात् NCF पुनश्च RTE उभयोः आगमनात्, उभयोः मार्गदर्शनानुसारं RTE भवन्तः जानन्ति एव, रैट् टु एजुकेशन्, पुनश्च NCF नेशनल् करिकुलम् फ्रेम्वर्क्, उभयोः विषये अहं वीडियो निर्मितवान्। वीडियो ऐ बटन् मध्ये अस्ति, गत्वा द्रष्टुम् अर्हन्ति। तत्र त्रिभाषासूत्रविषये चालयितुं किं राज्यस्तरेषु आदेशं ददाति। अतः तदनुगुणमेव ओडिशाप्रदेशे अपि 2010 वर्षतः एव संस्कृतशिक्षायाः षष्ठीकक्षातः आरम्भः भवति। षष्ठीकक्षायाः छात्राणां कृते यत् संस्कृतपुस्तकम् अस्ति तद् भवति भाषाकलिका। एतदपि प्रश्नं कदाचित् भवितुम् अर्हन्ति। अग्रे अस्ति पुनश्च 2011 मध्ये सप्तमीकक्षायाः छात्राणां कृते एव संस्कृतपाठनस्य आरम्भः भवति। अनिवार्यरूपेण तृतीयभाषा अस्ति, अनिवार्यरूपेण पाठनस्य आरम्भः भवति। पुनश्च यतोहि संस्कृतछात्राः सन्ति, अतः संस्कृतछात्रान् पाठयितुं शिक्षाशास्त्री अपि आवश्यकता अस्ति। अतः ओडिशास्तरे एव जगन्नाथविश्वविद्यालये 2012 वर्षतः एव शिक्षाशास्त्रिविभागस्य आरम्भः भवति। पुनश्च शिक्षकाणां प्रशिक्षणम् आरम्भः भवति 2013 तमवर्षे। अर्थात् भवन्तः जानन्ति एव, सिटी इति एकं कोर्स् भवति, यथा BEd अस्ति तथैव DLED अस्ति। अर्थात् तद् वयं सामान्यरूपेण सिटी इति वदामः। तत्र सिटी पाठ्यक्रमे यतोहि सिटी ये कुर्वन्ति छात्राः ते माध्यमिकस्तरे अर्थात् षष्ठी सप्तमी अष्टमी छात्राणां कृते पाठयन्ति। अतः तत्र सिटी पाठ्यक्रमे संस्कृतविषयं 2013 तमवर्षे सर्वकारः योजयति। पुनः इदानीं किमस्ति, अष्टमी नवमी दशमी श्रेणीछात्राणां कृते संस्कृतं वैकल्पिकविषयरूपेण अस्ति, किन्तु तदपि तृतीयभाषारूपेण अस्ति। यदि वयं CBSE भागं पश्यामः, तत्र षष्ठी सप्तमी अष्टमी श्रेणीछात्राणां कृते संस्कृतविषयः अस्ति, तदपि अनिवार्यविषयरूपेण अस्ति। अग्रे इदानीम् एतदासीत् एव उत्कलप्रदेशस्य सामान्यसंस्कृतविषयस्थितिः, एतत् चर्चां कृतवन्तः। इदानीम् अग्रे गच्छामः। इदानीम् आयोगानां विषये पश्यामः। प्रारम्भिकसमये 1948 तमवर्षे विश्वविद्यालय आयोगः आगच्छति। पुनश्च मुदालियर् आयोगः, यस्य नाम अपि भवति वैकल्पिकनाम माध्यमिकशिक्षा आयोगः इति भवति। पुनश्च संस्कृत आयोगः 1956-57 तमे वर्षे आगच्छति, यः त्रिभाषासूत्रं प्रति अधिकं ध्यानं ददाति। एतस्य मुख्य आसीत्, अध्यक्षः आसीत् सुनीति चट्टर्जी महोदयः। पुनश्च विश्वविद्यालय अनुदान आयोगः, कोठारी आयोगः 1964-65 इति केचन वदन्ति, कुत्रचित् 66 अपि लिखितमस्ति। पुनश्च NCF 2005, पुनश्च RET अर्थात् अत्र RTE भवति, RTE स्थाने टङ्कणदोषात् एव RET अभवत्। RTE 2009 आगच्छति, अत्र संस्कृतशिक्षाविषये अर्थात् त्रिभाषासूत्र पुनश्च संस्कृतविषये अधिकं चर्चां भवति। अन्तिमवारं द्वितीयसंस्कृतायोगस्य निर्माणः अभवत् 2014-15 तम वर्षे। एतस्य मुख्यमासीत् सत्यव्रतशास्त्री महोदयः।
पद्मश्री आसीत् पुनश्च ज्ञानपीठ साहित्य अकाडेमी पुरस्कारमपि महोदय प्राप्तवान्। एते सर्वे आयोगाः एव संस्कृतस्य विकासाय सर्वदा कार्यरतः। इदानीम् अग्रे पश्यामः विश्वस्तरे संस्कृतस्य का स्थितिः अस्ति, विश्वस्तरे संस्कृतज्ञाः संस्कृताय किं किं कुर्वन्ति। विल्सन् महोदयः एच्.एस्. विल्सन् महोदयः उक्तवान् एव भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिः तथा। एतद् वाक्यं विल्सन् महोदयः एव वदति। बहुवारं परीक्षासु अपि आगच्छति कः भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिः तथा इति उक्तवान्। तत्र वयं लिखितुं पारयामः विल्सन् महोदयः इति। पुनः माक्समुल्लार् महोदयः ऋग्वेदस्य अनुवादं करोति। तथैव चार्ल्स् विल्किन्स् महोदयः श्रीमद्भगवद्गीता पुनश्च हितोपदेश उभयोः अनुवादं करोति। तस्य कालः भवति 1785 वर्षे एव। पुनः सार् जीन्स् महोदयः अभिज्ञानशाकुन्तलम् इति अनुवादं करोति। पुनश्च इतोपि एकः महत्त्वपूर्णविषयः अस्ति 1783 इति भवति। 1783 तमवर्षे अस्माकं भारतस्य राजधानी कोल्कत्तानगरम् आसीत्। तत्रापि आङ्ग्लजनाः संस्कृतस्य सुरक्षानिमित्तं संस्कृतभाषा प्रचारप्रसारनिमित्तं बहु किमपि कार्यं कृतवन्तः। इदानीं वयं शिक्षणपद्धतीनां भाषाकौशलानां विषये सामान्यरूपेण चर्चां कुर्मः। वयं जानीमः एव भाषा मुख्यतः द्विविधा भवति यथा लिखितभाषा पुनश्च मौखिकभाषा। मौखिकभाषा इति चिन्तयामः चेत् तत्र भवति श्रवणं पुनश्च भाषणम्, एतद्द्वयं भवति मौखिकभाषा। पुनश्च यदि लिखितम् इति चिन्तयामः तत्र पठनं पुनश्च लेखनम्, एतद्द्वयं लिखितभाषारूपेण भवति। भाषा किम् अस्ति, भाषामपि द्विविधा भवति। यथा भाषाद्वारा जनाः भावं ग्रहणं कुर्वन्ति पुनश्च भावमपि परिप्रकाशनं कुर्वन्ति। अतः श्रवण पुनश्च अत्र भवन्तः द्रष्टुम् अर्हन्ति श्रवणकौशलं पुनश्च पठनकौशलद्वारा छात्राः स्वस्य भावम् एव किं कुर्वन्ति, स्वस्य भावं न प्रकटयन्ति, अत्र भावग्रहणं कुर्वन्ति पठित्वा श्रुत्वा। किन्तु छात्राः भाषणद्वारा पुनश्च लिखनद्वारा स्वस्य भावं प्रकाशनं कुर्वन्ति। भावप्रकाशनाय अर्थात् अभिव्यक्तिनिमित्तं कौशलद्वयं भाषणं लेखनं, ग्रहणाय श्रवणं पठनम्। इदानीं प्रत्येककौशलविषये सामान्यरूपेण चर्चां कुर्मः अपि। श्रवणकौशलं भवति भाषाशिक्षणस्य प्रथमकौशलं भवति। ध्वनिग्रहणप्रक्रिया एव भवति श्रवणकौशलं। श्रवणकौशलस्य विकासः कुतः भवति? गुरुमुखात् भवति। परिवारसदस्यानां कण्ठात् मुखात् एव वाणी श्रुत्वा एव अस्माकं श्रवणकौशलस्य विकासः भवति। आकाशवाणीतः एव श्रवणकौशलस्य विकासः भवति। दूरवाणीतः, ध्वनिमुद्रणयन्त्रतः, सङ्गणकतः, ध्वनिविस्तारकयन्त्रतः, दूरदर्शनतः। एते 8 संसाधनानि सन्ति येन वयम् अस्माकं श्रवणकौशलस्य बुद्धिं कुर्मः। यथा ये उत्कलीयाः छात्राः सन्ति ते यदि हिन्दीं भाषां वक्तुं समर्थाः सन्ति ते हिन्दीभाषा व्याकरणं न अधीतवन्तः, तथापि ते दूरदर्शनात् आकाशवाणीतः एव श्रुत्वा एव स्वस्य भाषादक्षतां वृद्धिं कृतवन्तः। श्रवणकौशलं द्विविधम् अस्ति। तत्रापि किमस्ति, सामान्यश्रवणम् एकमस्ति तत्र सामान्यश्रवणं, पुनश्च द्वितीयं भवति चयनात्मकश्रवणं। सामान्यश्रवणं, द्वितीयमस्ति चयनात्मकश्रवणं। जानीमः सामान्यश्रवणम् इत्युक्ते किं? सामान्यश्रवणम् इत्युक्ते विषयागताः ये विषयाः भवन्ति, विषय अन्तर्भुक्ता यः विषयः भवति तदेव भवति सामान्यश्रवणम् इति। विषयागत अर्थात् शिक्षकः यत् किमपि पाठयति कक्षामध्ये तदेव यदि छात्रः सम्यक् रूपेण शृणोति तद् वयं सामान्यश्रवणम् इति वक्तुं शक्नुमः। सामान्यश्रवणे अपि 5 भागाः सन्ति वक्तुं शक्नुमः। यथा पर्याप्तश्रवणं, पुनश्च शान्तचित्तश्रवणं, तृतीय अस्ति एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। एतेषां विषये सामान्यरूपेण एव अत्र स्पष्टतां करोमि। पर्याप्तरूपेण अर्थात् यत् विषयं वयं श्रोतुम् इच्छामः तद् यदि वयं वारं वारं पठामः, वारं वारं शृणुमः तदेव भवति पर्याप्तश्रवणं। यथा शिक्षकः पाठयति तदनन्तरं वयं वारं वारं तद् विषयं यदि श्रोतुम् इच्छामः तदेव भवति पर्याप्तश्रवणम् इति। शान्तचित्तश्रवणं, यदा शान्तेन सह यदा यत्किमपि वयं शृणुमः तदेव भवति शान्तचित्तश्रवणम् इति। यथा कक्षायां शिक्षकः पाठयति सर्वे छात्राः शान्तचित्तेन शृणोति। एकाग्रश्रवणम्, एकाकी एव कमपि विषयं वयं यदा पठामः अथवा शृणुमः, यथा यूट्यूब्तः वयं वीडियो पश्यामः तदेव भवति शान्तचित्तश्रवणम् इति। अनौपचारिकम् अर्थात् विषयः बहिर्भूतः विषयः अस्ति तदेव अस्ति अनौपचारिकश्रवणम् इति।
बाधाहीनश्रवणं स्वप्रकोष्ठे तिष्ठामः तत्र किमपि बाधा नास्ति तदेव भवति बाधाहीनश्रवणम् इति। चयनात्मकश्रवणविषये चिन्तयां शृणुमः इदानीं पश्यामः चयनात्मकश्रवणे के के विषयाः सन्ति। चयनात्मकश्रवणे विषयबहिर्भूतः भवति, अर्थात् शिक्षकः पाठनकाले यत्किमपि उदाहरणं वदति तद् यदि वयं श्रुत्वा यदि मनसि स्थापयामः तदेव भवति चयनात्मकश्रवणः इति। अत्र उदाहरणानि इति अहम् अत्र सामान्यरूपेण लिखितवान्। तत्र के सोपानानि सन्ति। अत्र समस्यामूलकः अर्थात् अर्थं न ज्ञानं भवति अथवा वारं वारं पठामः, नूतनशब्दं शृणुमः, संरचनात्मकशब्दं शृणुमः, व्याकरणरूपं शृणुमः, सन्दर्भगतवाक्यं शृणुमः। अतः एते सर्वे भवन्ति चयनात्मकश्रवणस्य एव सोपानानि। एतत् श्रवणकौशलविषये अहम् उक्तवान्। प्रश्नः भवितुम् अर्हति, बाधाहीनश्रवणः कस्य श्रवणस्य अन्तर्भुक्तः? तत्र सामान्यश्रवणस्य अन्तर्भुक्तः भवति बाधाहीनश्रवणम्। एकाग्रश्रवणस्य अर्थः कः? एकाकी स्थित्वा श्रवणीयम् एव एकाग्रश्रवणस्य अन्तर्भुक्तः भवति। अग्रे अस्ति भाषणकौशलं। भाषणकौशलं भवति द्वितीयकौशलम्। अस्माकं भाषापाठनस्य द्वितीयकौशलं भवति भाषणं। वर्णात्मकशब्दानां परिप्रकाशनम्, अर्थात् यत्किमपि अस्ति अस्माकं चिन्तने तदेव वयं वदामः, अर्थात् एषा भवति मौखिक अभिव्यक्तिः अपि भवति। एतस्मिन् विषये चाणक्य किं वदति? विद्याप्रमाणं मुखभाषणम्, अर्थात् वयं कियत् तस्य प्रमाणं किं भवति? अस्माकं मुखं भवति। एतस्मिन् विषये चाणक्य वदति। ऐषमः OSSTT परीक्षा मध्ये अपि प्रश्नः आसीत्, डेस् प्रमाणं मुखभाषणम् इति। तत्र वयम् उत्तरं दातुं शक्नुमः विद्याप्रमाणं मुखभाषणं। भाषणेन वयं ज्ञातुं पारयामः कः कियत् अधीतवान् इति। भाषणं त्रिविधं भवति। एकं भवति उच्चारणम्, अत्र उच्चारणं उच्चाचरम् अभवत् उच्चारणं। द्वितीयम् अस्ति प्रारम्भिकसमये उच्चारणं, पुनश्च सम्भाषणं, पुनश्च भाषणदक्षता। एवं प्रकारेण अस्माकं भाषणशिक्षणं किं भवति? त्रिविधं भवति। प्रारम्भिकसमये छात्रान् उच्चारणं पाठयामः, वर्णस्य उच्चारणं तत्र बोधयामः, अनन्तरं तत्र सम्भाषणं पाठयामः, सम्भाषणे वयं तं प्रत्येकं बिन्दुं पाठयामः कथं भाषणं करणीयम्, अनन्तरं पुनश्च तस्य भाषणदक्षतां वर्धनं कुर्मः। वाणीविषये अत्र अस्ति। वाणी चतुर्धा भवति। प्रारम्भिकवाणी अस्ति ब्रह्मस्वरूपा अर्थात् परा, प्रारम्भिकसमये अस्ति परा, अनन्तरम् अस्ति परा भवति ब्रह्मस्वरूपः। पश्यन्ति किं भवति? परयाणि यदा सामान्यतया प्रकाशितं तदेव भवति पश्यन्ति इति। अग्रे अस्ति मध्यमा। मध्यवाणी हृदयतः एव मुखं पर्यन्तम् आनयति, मध्ये सः तिष्ठति, अन्तःसङ्कल्परूपा भवति, अतः एषा भवति मध्यमवाणी। अन्ते अस्ति वैखरी। वैखरीवाणी भवति मुखनिःसृतवाणी, अस्माकं मुखात् यत् आगच्छति तदेव भवति मुखनिःसृतवाणी भवति वैखरी इति। अत्यन्त महत्त्वपूर्ण अंशः अस्ति। प्रायतः परीक्षासु एतादृशाः प्रश्नाः अपि एतस्मात् सन्दर्भात् अपि आगच्छन्ति, अतः वाणीविषये भवन्तः सम्यक् रूपेण पश्यन्तु। अग्रे पश्यामः। अद्यतन वीडियो किञ्चित् अधिककालं पर्यन्तं भविष्यति, यतोहि सम्पूर्णपाठ्यक्रमः अत्र चर्चां भविष्यति, अतः अधिककालं भविष्यति एव। अग्रे पश्यामः। पठनकौशलसन्दर्भे चर्चां कुर्मः। तृतीयकौशलं भवति पठनकौशलं। भावग्रहणस्य एव एतत् कौशलं वर्तते, कश्चन अंशः। पठनकौशले चक्षुकार्यमेव अधिकं भवति। यथा चक्षुः गतिं करोति, अनन्तरं चक्षुः एव विषयं स्मृतिमध्ये संस्थापयति, पुनश्च यदि किमपि विषयं विस्मरति पुनश्च पश्चात् गति पुनः चक्षुः एव करोति। अतः पठनकार्ये वा पठनकौशले चक्षुः योगदानं महत्त्वपूर्णं भवति। पठनकौशलस्य उन्नतिनिमित्तं छात्राणां वयं सोपानत्रयं वयं पालयितुं शक्नुमः। यथा मुखरता, भावग्रहणीयता, पुनश्च पठनगति। मुखरता अपि द्विविधं भवति। एकं भवति सस्वरपठनं, पुनश्च अग्रिमम् अस्ति मौनपठनं। मुखरतमपि द्विविधं भवति, सस्वरपठनं, मौनपठनं। सामान्य मुखरता अर्थात् मुखं रतः अर्थात् यत्र मुखं सर्वदा कार्यं करोति। सामान्यरूपेण अर्थं भवन्तः अवगच्छन्तु। मुखरता अर्थात् यत्र मुखं सर्वदा रतः भवति। रतः अर्थात् कार्यं करोति। कुत्र कार्यं करोति इत्युक्ते सस्वरं यदा पठामः तदा मुखं कार्यं करोति, यदा मौनं वाचनं कुर्मः तदा अपि अस्माकं मुखं कार्यं करोति। मुखं विना पठनं भवितुं न अर्हति। तत्र सस्वरपठनमपि चतुर्विधं भवति। सस्वरपठनमपि चतुर्विधं, यथा लययुक्तं पठनं, मौखिकपठनं, आक्षरिकपठनं, गृहपठनं।
लययुक्तम् अर्थात् यदा किमपि वयं गद्यं भवतु पद्यं भवतु तदा वयं यदि प्रत्येकं बिन्दुं पठामः विरामचिह्नेन सह यदा पठामः तदेव भवति लययुक्तं। मौखिकं शान्तस्वरेण यदा पठामः तदेव भवति मौखिकम् इति। मौनपठनमपि द्विविधं भवति, यथा यन्त्रवत् पठनम् अवघोषपठनं। यन्त्रवत् अर्थात् यन्त्रवत् बहु क्षिप्रगत्या पठनमेव भवति यन्त्रवत्। अवघोष अर्थात् वारं वारं पठनं। भावग्रहणीयता मध्ये भवति गहनपठनं पुनश्च विस्तृतपठनं। यदा कदापि अस्माकं विषयस्य स्मरणं न भवति तदा वयं गहनरूपेण पठामः तत् विषयं, तदेव भवति गहनपठनम् इति। पुनश्च पठनगतिविषये अत्र सामान्यरूपेण लिखितः अस्ति। पठनगतिः भवति कदाचित् मन्दः भवति, कुत्रचित् सामान्यः भवति, कुत्रचित् द्रुतः भवति। मन्दपठनं किं भवति? निषिद्धः भवति। मन्दपठनं न ग्रहणीयः भवति, निषिद्धः तु नास्ति, न ग्रहणीयः भवति। सामान्यपठनं तु चलति एव। सामान्यपठनविषये अत्र पूर्वमेव स्पष्टतां कृतवान्। द्रुतपठनं मास्तु इति अत्र वदति। सस्वरपठने किं भवति? यदा सस्वरं वयम् उच्चारणं कृत्वा ध्वनिं कृत्वा पठामः तदा अधिककालः गच्छति, विषये अपि स्मरणे न भवति, अतः मौनपठनाय सर्वे इच्छां प्रयच्छन्ति। पुनश्च भाषणश्रवण अपेक्षया पठनेन ज्ञानं वर्धते। एतदपि किञ्चित् धारणे स्थापनीयं। पठनेन किं ज्ञानवर्धनं भवति। उच्चैः निषिद्धः अस्ति, यतोहि उच्चैः यदि कश्चन पठति चेत् तस्य विषयं आवर्षम् अथवा आजीवनं स्थापयितुं न अर्हति, अतः मौनपठनाय एव सर्वे वदन्ति। पुनश्च पठनकौशलं छात्राणां विकासाय अपि विधित्रयम् अत्र उपलब्धः अस्ति, यथा वर्णविधिः प्रारम्भिकसमये, अनन्तरं शब्दविधिः, पुनश्च वाक्यविधिः। प्रत्येकस्य विषयः तद् भवतु पठनं भवतु अथवा लेखनं भवतु, उभयोः मध्ये तथैव चलति। वर्णस्य ज्ञानं, द्वितीये शब्दज्ञानं, तृतीये भवति अन्तिमं भवति, तृतीये किम् आगच्छति एव वाक्यज्ञानम् इति। लेखनकौशलम् अस्ति, अन्तिमं कौशलं भवति। सर्वाधिककठिना विधिः एषा अस्ति, संशयः नास्ति एव, यतोहि यः लेखितुं पारयति सः तु उत्तीर्णतां प्राप्तुम् अर्हति इति अपि कुत्रचित् सूक्तिः अस्ति। सर्वाधिककठिना विधिः एषा वर्तते। वाचिकक्रियायाः वर्णरूपेण लेखनम् एव लेखनम् इति भवति। वाचिकं यद् वयं भाषणरूपेण वदामः तस्यैव वर्णरूपेण स्थापनम् एव भवति लेखनम् इति। यत् किमपि अहं वदामि तस्य सारांशरूपेण अत्र लिखितः अस्ति। अहं यद् वदामि तद् भवति भाषणकौशलं, भवन्तः एतत् शृण्वन्ति भवतः श्रवणकौशलस्य विकासः भवति, किन्तु यत् पश्यन्ति तदेव भवति लेखनकौशलम् इति। लेखनं पठनकौशलस्य विकासः भवति। मौखिकभावस्य स्थायिरूपं प्रदानमेव भवति लेखनं। मौखिकरूपेण यद् वयं वदामः तस्य स्थायिभावमेव भवति लेखनम् इति। लेखनविषये माण्टेसरविधिः प्रसिद्धः अस्ति। माण्टेसरविधिः वदति नेत्र हस्तः कर्णयोः प्रशिक्षणेन लेखनं किं करोति? बलं ददाति। माण्टेसरविधिः वदति प्रश्नः भवितुम् अर्हति, नेत्र हस्त कर्ण सर्वेषां कृते एव बलं ददाति लेखनकौशलं। सुलेखाय त्रयविधयः निश्चिताः सन्ति। एकः अस्ति अनुलेखः, पुनश्च अस्ति प्रतिलेखः, अग्रे अस्ति श्रुतलेखः। इतोपि कुत्रचित् लिखितमस्ति रचनानिबन्धलेखः इति। अत्र अहं लिखितवान् सामान्यरूपेण। रचनानिबन्धलेखः अपि अत्र अंशः कश्चन भवति। बारहतन्त्रमध्ये लिपिपञ्चधः इति लिखितमस्ति। एतद् ऐसमः प्रश्नः आसीत् एव, लिपि कथितः इति। बहुजनानाम् अशुद्धः अभवत्, अतः अत्र अहं स्थापितवान्। लेखनसन्दर्भात् अस्ति अतः स्थापितवान्। लिपि मुख्यतः पञ्चधः भवति। मुद्रालिपि अयं विषयः अहं साक्षात् ओडिशासर्वकारस्य पुस्तकात् एव स्वीकृतवान्। अत्र कः लिपयः सन्ति? मुद्रालिपिः अस्ति, शिल्पलिपिः अस्ति, सार्वजनिकलिपिः अस्ति, सार्वजनिकलिपिः अस्ति, कलनालिपिः अस्ति, पुनश्च मुरुजलिपिः अस्ति। कलन इति नास्ति, अत्र कलमः भवति, क्षम्यतां। पञ्चधः लिपिविषये अस्ति। मुद्रालिपि, शिल्पलिपि, सार्वजनिकलिपि, पुनश्च कलमलिपि, मुरुजलिपि। एवं प्रकारेण अस्माकं लिपि पञ्चधः भवन्ति। लिपिसन्दर्भे अपि स्वतन्त्र वीडियो अस्ति, ऐ बटन् मध्ये गत्वा द्रष्टुम् अर्हन्ति। किन्तु तत्र लिपि पुनश्च अत्र लिपिमध्ये एव बहु प्रभेदः अस्ति। अग्रे पश्यामः। एतत् सर्वं तु आसीत् भाषाशिक्षणसन्दर्भे। एकं भागं वयम् इदानीं समाप्तं कृतवन्तः। इदानीं द्वितीयं भागं प्रति गच्छामः। अत्र पद्धतीनां विषये चर्चां कुर्मः। प्रारम्भिकसमये अस्ति प्रत्यक्षपद्धतिः इति। प्रत्यक्षपद्धतिः इत्युक्ते डैरेक्ट् मेथड् भवति। यं कामपि भाषां तया भाषा यदि वयं पाठयामः तद् सा एव पद्धतिः भवति प्रत्यक्षपद्धतिः। यथा अस्माकम् इदानीन्तन कक्षा चलति, संस्कृतविषयः अस्ति, अहं संस्कृतेन वदामि, संस्कृतेन भवन्तः शृण्वन्ति, अतः एषा भवति प्रत्यक्षपद्धतिः। पुनश्च भाषाज्ञानबुद्धिनिमित्तम् एषा पद्धतिः अत्यन्त उपयोगी अस्ति।
छात्राणां यदि ज्ञानवर्धनाय भवन्तः इच्छन्ति तर्हि संस्कृतं संस्कृतेन पाठयन् तेन बहु लाभः भवति, तेषां ज्ञानवर्धनं भवति। पठने लिखने भाषणे पर्याप्तः अवसरः अत्र उपलभ्यते। पठने भवतु अथवा लेखने भवतु अथवा भाषणे भवतु, सर्वत्र पर्याप्त अवसरः एव अत्र प्राप्तं भवति। अत्र पर्याप्त अवसरः एव सर्वे प्राप्नुवन्ति, भाषां वक्तुमेव समयः प्राप्नुवन्ति। प्राथमिकस्तरे एषा पद्धति उपयुक्ता न। प्राथमिकस्तरे अर्थात् ये बाल्यकाले आरम्भन्ति, अर्थात् लघुछात्राणां कृते प्रथमा द्वितीया तृतीया चतुर्थी कक्षापर्यन्तं यदि प्रत्यक्षपद्धतिद्वारा पाठयामः तर्हि तत्र उपयुक्ता नास्ति। पठनसामग्रीणाम् अभावेन कक्षा निरसा भवति। यत् पठनसामग्री यदि वयं विषयं पाठयामः तत्र यदि अस्माकं पठनसामग्र्यः यदि नास्ति तर्हि वयम् अस्माकं कक्षा किं भवति, सम्पूर्णरूपेण निरसा एव भवति। अत्र पञ्चसोपानानि सन्ति प्रत्यक्षपद्धतिं सञ्चालयितुं। कक्षामध्ये प्रस्तुति, उपस्थापना, तुलना, आत्मीकरणं, प्रयोगः, एवं प्रकारेण अत्र पञ्चसोपानानि सन्ति। पञ्चसोपानानां व्यवहृत्य वयम् अस्माकं कक्षां सञ्चालयितुं शक्नुमः। भवितुम् अर्हति प्रश्नः, प्रत्यक्षपद्धत्यां कति सोपानानि सन्ति? पञ्चसोपानानि एव सन्ति। अग्रिमः विधिः अस्ति परोक्षपद्धतिः। परोक्षपद्धतिविषये सामान्यचर्चां कुर्मः। परोक्षपद्धतिः भवति पद्यशिक्षणव्यवहारं भवति, पुनश्च सूत्रविधिः नाम्नापि एषा पद्धतिः परिचिता अस्ति। केवलं परोक्षपद्धतिः पद्यशिक्षणव्यवहारः भवति इति न, कुत्रचित् गद्यशिक्षणम् अपि भवति, यथा नाटकशिक्षणे भवतु अथवा अन्यकथा वा कथनसमये भवतु। एतस्मिन् समये किं भवति, वयं यद् वदामः तदेव तत्र न उपस्थापयामः। अर्थात् तत्र पद्यशिक्षणे अर्थात् किं भवति, पद्यशिक्षणे प्रत्येकस्य पदस्य अर्थः तथैव न आगच्छति, कुत्रचित् भिन्नरूपेण आगच्छति। अतः पद्यशिक्षणे परोक्षपद्धत्याः प्रयोगः भवति। मौखिककार्ये अधिकं ध्यानं एषा पद्धतिः ददाति। अनया पद्धत्या अधिकं मौखिककार्यं भवति, अतः परोक्षपद्धत्याः कार्यम् एवं प्रकारेण भवति। सामान्यरूपेण अत्र वदामि, यतोहि एतस्मिन् विषये पूर्वमेव अहं विस्तृतरूपेण वीडियो कृतवान्, तत्रापि भवन्तः गत्वा द्रष्टुम् अर्हन्ति एव प्रत्येकं विषयम्। अग्रे अस्ति आरोहपद्धतिः। आरोहपद्धत्याः बहु अनेकानि नामानि सन्ति। यथा एतस्य पद्धत्याः पर्यायपदी भवति आविष्कारपद्धतिः, पुनश्च मनोविज्ञानिपद्धतिः, एवं प्रकारेण एतस्य पद्धत्याः अनेकाः नामाः सन्ति। यथा इतोपि एकः नाम अस्ति आविष्कारपद्धतिः इति कथनस्य अत्र अभिप्रायः भवति, अत्र नूतनानां विषयाणाम् अत्र आविष्कारः भवति। उदाहरणनाम अत्र नूतन उदाहरणनाम अत्र प्रविष्टः भवति, अतः एषा पद्धतिः अपि आविष्कारपद्धतिः नाम अपि प्रचलिता अस्ति। छात्राणाम् अनुगुणम् एषा पद्धतिः चलति, अतः मनोविज्ञानिपद्धतिः नाम्ना अपि एषा पद्धतिः प्रचलति। अत्र पञ्चसोपानानि सन्ति, क्षम्यतां चतुर्सोपानानि सन्ति, चत्वारि सोपानानि। उदाहरणं, निरीक्षणं, नियमनिर्धारणं, परीक्षणम्। एतस्याः पद्धत्याः एषा क्रमः अस्ति। प्रारम्भिकसमये उदाहरणं, तदनु निरीक्षणं भविष्यति, पुनश्च नियमनिर्धारणं भविष्यति, अनन्तरं परीक्षणं, मूल्याङ्कनं भविष्यति। अग्रिमबिन्दुः अस्ति लक्ष्यम् अनुलक्षणम्। अर्थात् लक्ष्यम् अर्थात् अस्माकं नियमम् अर्थात् सूत्रं प्रति अस्माकं लक्ष्यम् अस्ति, तदनुगुणं वयं यत् उदाहरणं स्थापयामः तदेव सर्वं भवति, अन्यम् एकमेकः अंशः। अतः प्रश्नः भवितुमर्हति, लक्ष्यम् अनुलक्षणं किं भवति? लक्ष्यम् अनुलक्षणम् आरोहपद्धतिः भवति। अत्र कण्ठस्थीकरणस्य आवश्यकता नास्ति। यथा परम्परागतकाले संस्कृतम् अस्माकं किम् आसीत्, कण्ठस्थीकरणस्य आसीत्, अतः छात्राः अमरकोशं रटनं कुर्वन्तः आसन्, किन्तु अत्र रटनस्य आवश्यकता नास्ति, कण्ठस्थीकरणस्य आवश्यकता नास्ति। पुनश्च व्याकरणशिक्षणे एषा पद्धतिः अत्यन्तं सुलभा अपि वर्तते। एतदासीत् आरोहपद्धतिसम्पर्के। इदानीम् अवरोहपद्धतिविषये चर्चां कुर्मः। व्याकरणपाठनम् अनया पद्धतिद्वारा भवति। अमनोवैज्ञानिकपद्धतिः नाम्ना अपि एषा पद्धतिः परिचिता अस्ति। अत्र कण्ठस्थीकरणस्य आवश्यकता अस्ति, अतः छात्राणाम् अनुगुणम् अत्र एषा पद्धतिः न चलति, अतः अमनोवैज्ञानिकपद्धतिः नाम्ना अपि एषा पद्धतिः परिचिता अस्ति। लक्षणम् अनुलक्ष्यप्रदर्शनं भवति। नियमम् उदाहरणं प्रति गमनात् पूर्वमेव अत्र नियमनिर्धारणं भवति, अतः लक्षणम् अनुलक्ष्यप्रदर्शनम् इति अत्र वदन्ति। अत्रापि तथैव चत्वारि सोपानानि सन्ति, अर्थात् प्रारम्भिकसमये नियमः आगच्छति, अनन्तरं स्पष्टीकरणं भवति नियमस्य, पुनश्च नियमस्य प्रयोगप्रदर्शनं भवति, अर्थात् उदाहरणम् आगच्छति, तदनु तस्य मूल्याङ्कनं भवति। यथा इको यणाचि इति सूत्रं प्रारम्भिकसमये शिक्षकः वदति, अनन्तरं सूत्रमुक्त्वा प्रतियुक्त अपि इति उदाहरणं प्रति गच्छति।
अनया पद्धत्या किं भवति छात्राणां स्मरणशक्तेः वर्धनं भवति पुनश्च स्मरणशक्तेः वर्धनं भवति इतोपि छात्रान् नियमान् कण्ठस्थीकर्तुम् अपि इच्छन्ति व्याकरणं पठितुम् अत्र तथा छात्राः इच्छां न प्रदर्शयन्ति इतोपि एकं बिन्दुद्वयम् अत्र अहं स्थापितवान् सूत्रम् इत्युक्ते भवति अल्प अक्षरम् अर्थात् बहु विषयः अस्ति तस्य लघुरूपेण स्थापनं भवति सूत्रम् इति यथा इको यणाचि एतकं सूत्रं भवति एतस्य अर्थं किं भवति इक् इति प्रत्ययस्य स्थाने यण् इति यस्य आदेशः भवति अर्थात् इक् इत्युक्ते के तत्र नियमनिर्धारणं भवति अतः सूत्रम् अर्थात् अल्प अक्षरम् एव भवति पदच्छेदः इत्युक्ते किं पदानां विच्छेदः अग्रे पश्यामः अन्वयपद्धतिविषयः अस्ति अन्वयपद्धतिः अर्थात् पद्यश्लोक सुभाषितानां पाठनकाले भवति पद्यम् इत्युक्ते तु केवलं वयं रघुवंशः मेघदूतम् इत्यादि न सुभाषितानि यदि पाठयामः तत्रापि एतस्य आवश्यकता भवति पुनश्च श्लोकानां पाठने अपि एतस्य व्यवहारः भवति अत्रापि पद्धतिद्वयमस्ति दण्डान्वयपद्धतिः पुनश्च खण्डान्वयपद्धतिः अन्वयपद्धतिः तु चलति एव किन्तु अन्वयपद्धत्याः भागद्वयम् अस्ति एकः अस्ति दण्डान्वयः अन्यः एकः अस्ति खण्डान्वयः इति पुनश्च अस्माकं श्लोके अपि चत्वारः पादाः भवन्ति श्लोके चत्वारः पादाः भवन्ति ऐषमः प्रश्नः अपि आसीत् श्लोके कति पादाः भवन्ति अतः अस्माकं श्लोके मुख्यतः चत्वारः पादाः प्रायतः भवन्ति अन्वयपद्धत्याः कश्चन क्रमः अस्ति प्रारम्भिकसमये कर्ता तदनु क्रिया तदनु कर्मपदस्य अन्वेषणं भवति अनन्तरं विशेषणस्य योजनं कृत्वा एव अन्वयपद्धतिः चलति पुनरेकवारं स्मरणे स्थापयन्तु कर्ता तदनु क्रिया पुनश्च कर्म अनन्तरं विशेषणपदस्य पद्धतिद्वयम् अस्ति खण्डान्वय दण्डान्वय खण्डान्वयपद्धतिविषये सामान्यरूपेण चर्चां कुर्मः खण्डान्वयपद्धतिः भवति प्रश्नोत्तरपद्धतिः अत्र एकं सुभाषितम् अथवा श्लोकं प्रारम्भिकसमये शिक्षकः वदति अनन्तरं तस्मात् आधारीकृत्य एव श्लोकम् आधारीकृत्य अथवा सुभाषितम् आधारीकृत्य शिक्षकः प्रश्नान् पृच्छति उदाहरणरूपेण विद्या ददाति विनयं विनयात् याति पात्रतां प्रारम्भिकसमये शिक्षकः क्रियापदं चयनं करोति अनन्तरं प्रश्नं करोति का विद्यां ददाति अथवा कुतः विनयम् आगच्छति एवं प्रकारेण प्रश्नोत्तरद्वारा एव कक्षां चालयति ऐसा पद्धति मनोविज्ञानी पद्धति अस्ति यथा आरोह पद्धति अस्ति तथैव ऐसा पद्धति अपि मनोविज्ञानी पद्धति भवति अनया पद्धत्या व्याकरणज्ञानं छात्राणां न भवति प्रश्नोत्तरद्वारा तु कक्षा चलति किन्तु व्याकरणज्ञानम् एतस्मात् पद्धतितः प्राप्तं न भवति एतस्य पद्धत्याः सोपानानि सन्ति खण्डान्वयपद्धत्यां प्रारम्भिकसमये क्रियापदस्य अन्वेषणम् अनन्तरं कर्तृपदस्य चयनं भवति अर्थात् क्रियापदं प्रारम्भिकचयनं कुर्वन्ति अनन्तरं प्रश्नद्वारा एव कर्तृपदस्य उत्तरम् आनयन्ति अनन्तरं कर्मपदं पृच्छन्ति तदनु करणम् एवं प्रकारेण सम्पादनम् एवं प्रकारेण कक्षां चालयन्ति प्रश्नोत्तरमाध्यमेन एव सम्पूर्णं सुभाषितस्य अर्थम् आनयन्ति दण्डान्वयपद्धतिविषये चर्चां कुर्मः दण्डान्वयपद्धतिः भवति गद्यात्मका श्लोके प्रारम्भिकसमये यद् मुख्यवाक्यम् अस्ति तस्य अन्वेषणं भवति सम्पूर्णदण्डान्वयपद्धतिः गद्यात्मका एव अस्ति अर्थात् श्लोकस्य अन्वयं गद्यरूपेण स्थाप्य तदेव भवति दण्डान्वयः प्रारम्भिकसमये प्रधानवाक्यम् अन्वेषणं भवति तदनन्तरं कर्ता कर्म क्रिया आदीनां ज्ञानस्य आवश्यकता भवति कर्ता कः अस्ति कर्म कः अस्ति क्रिया कः अस्ति एतत् सर्वम् अनन्तरं शिक्षकः जानाति एतस्यां पद्धत्यां प्रारम्भिकस्य विशेषण अनन्तरं विशेष्य पुनश्च क्रिया असमापिका क्रिया एतेषाम् एव सम्यक् रूपेण संस्थापनीयं भवति एषा पद्धतिः नीरसा पद्धतिः भवति पुनश्च प्राथमिकस्तरे माध्यमिकस्तरे एषा पद्धतिः उपयुक्ता नास्ति यतोहि एतस्मिन् काले छात्राः क्रियापदकः कर्तृपदकः कर्मकः इत्यादि विषये ज्ञानं तेषां न भवति अतः प्राथमिक पुनश्च माध्यमिकस्तरे एषा पद्धतिः उपयुक्ता नास्ति अग्रे पश्यामः परीक्षणसन्दर्भे एतत् सर्वं तु अस्माकं शिक्षणसन्दर्भे एव आसीत् पद्धतीनां सम्पर्के इदानीं वयं परीक्षणं पुनश्च मूल्याङ्कनसन्दर्भे चर्चां कुर्मः किमपि कार्यं कुर्मः तस्य तु अन्ते परीक्षणम् अथवा मूल्याङ्कनं भवति एव छात्राणां तथैव परीक्षणं पुनश्च मूल्याङ्कनं भवति तथैव परीक्षणं भवति अस्माकं द्विविधम् एकमस्ति लिखित पुनश्च अन्यमेकं भवति मौखिक मौखिकलिखितरूपेण अस्माकं द्विविधं भवति परीक्षाद्वारा किं भवति छात्राणां ज्ञानस्य स्तरं वयं ज्ञातुं पारयामः बुद्धिकौशलविषये ज्ञातुं पारयामः कार्यशक्तिः अस्मात् तेषां कियत् अस्ति तदपि वयं ज्ञातुं पारयामः शिक्षणे अस्माकं त्रयः महत्त्वपूर्ण अंशाः भवन्ति एकः भवति पाठ्यक्रमः
पाठ्यक्रमः पुनश्च शिक्षणपद्धतिः अर्थात् या कापि अस्माकं पद्धतयः भवति ताः पद्धतयः अन्ते भवति परीक्षणम् अथवा मूल्याङ्कनं। परीक्षणविषये सामान्यरूपेण चर्चां कुर्मः। परीक्षणम् अर्थात् परीक्षा इति भवति। परीक्षासन्दर्भे सामान्यरूपेण चर्चां कुर्मः। परीक्षा अस्माकं मुख्यतः द्विविधा भवति। द्विविधा इत्युक्ते एका भवति लिखितपरीक्षा, अन्य एका अस्ति मौखिकपरीक्षा। लिखितनिबन्धपरीक्षाविषये सामान्यरूपेण चर्चां कुर्मः। अत्र किं भवति, अत्र लाङ्ग् टैप् आफ् क्वश्चिन् आगच्छति, पुनश्च शार्ट् टैप् आफ् क्वश्चिन् आगच्छति। लिखितनिबन्धपरीक्षा अपि द्विविधा भवति। लिखितनिबन्धपरीक्षा वस्तुनिष्ठपरीक्षा। वस्तुनिष्ठपरीक्षा मध्ये केवलं चयनात्मकप्रश्नाः भवन्ति। विषय किं भवति, लिखितनिबन्धपरीक्षा मध्ये कण्ठगता भवति। पुनश्च सम्पूर्णपाठ्यक्रमस्य अपि अस्माकं न पठनीयं। सम्पूर्णपाठ्यक्रमे पठनस्य आवश्यकता न भवति। आदितः अन्तपर्यन्तमपि पठनस्य आवश्यकता न भवति। पुनश्च छात्राः परीक्षार्थं न प्रस्तुताः भवन्ति। अत्र केवलं ज्ञानार्जनाय एव छात्राः सिद्धतां कुर्वन्ति। किन्तु वस्तुनिष्ठपरीक्षा मध्ये किं भवति, वस्तुनिष्ठपरीक्षायाः फलितानि विश्वसनीयानि भवन्ति, अर्थात् विश्वासग्रहणीया भवति। अतः छात्राः वस्तुनिष्ठपरीक्षा दातुम् अर्हन्ति। विभिन्नेषु स्तरेषु अपि वस्तुनिष्ठपरीक्षा एव भवति। अत्र पुनः किं वदति, कण्ठस्थीकरणस्य सम्पूर्ण आवश्यकता नास्ति। सम्पूर्णपाठ्यक्रमस्य पाठ्यं सम्पूर्णविषयान् पठितुम् एव आवश्यकता भवति। पुनश्च अधीतः विषयः चिरकालं यावत् वयं किम् अत्र स्वस्य स्मरणशक्ते संस्थापयितुं शक्नुमः, शीघ्रमपि विलुप्तमपि न भवति। एतदस्ति वस्तुनिष्ठपरीक्षा। वस्तुनिष्ठपरीक्षया मूल्याङ्कनं सर्वदा किं ग्रहणीयं भवति। अतः सर्वे तत् ग्रहणमपि कुर्वन्ति। सर्वेषु स्तरेषु अपि परीक्षा तादृशी परीक्षा भवति। अग्रे अस्ति मूल्याङ्कनं। मौखिकपरीक्षा अस्ति। मौखिकपरीक्षा द्विविधा अस्ति, शलाकापरीक्षा पुनश्च साक्षात्कार एव। मूल्याङ्कनं तथैव अस्माकं द्विविधम् अस्ति, आन्तरिकमूल्याङ्कनं पुनश्च बाह्यमूल्याङ्कनम्। आन्तरिकमूल्याङ्कनं किं भवति, दैनन्दिनप्रगतिविषये तत्र चर्चा भवति, गृहकार्यविषये छात्राः कियत् कृतवन्तः इत्यादिरूपेण वयं मूल्याङ्कनमपि छात्राणां कुर्मः। बाह्यमूल्याङ्कनं पश्यामः चेत् बाह्यमूल्याङ्कने कुत्र भवति, शैक्षिकसंस्थासु विश्वविद्यालयेषु एते सर्वे एव परीक्षाद्वारा छात्राणां बाह्यमूल्याङ्कनं कुर्वन्ति। विस्तृतरूपेण भवन्तः ऐ बटन् मध्ये वीडियो अस्ति, अथवा CBT पेपर् 2 मध्ये स्वतन्त्र प्लेलिस्ट् अस्ति। तत्रापि भवन्तः परीक्षणमूल्याङ्कनसन्दर्भे सम्पूर्णविषयान् पठितुम् अर्हन्ति। मूल्याङ्कनेन किं भवति, छात्राणां शारीरिकमानसिकबौद्धिकविषये वयम् अंशान् ज्ञातुं पारयामः। मूल्याङ्कनद्वारा परीक्षाद्वारा किं भवति, छात्राणां व्यक्तित्वं सामान्यरूपेण किं वयं ज्ञातुं पारयामः। मूल्याङ्कनेन छात्राणां व्यक्तित्वं सम्पूर्णं मापयितुं वयं पारयामः। एतत् मूल्याङ्कनं पुनश्च परीक्षणमध्ये सामान्यप्रभेदः अस्ति। सम्प्रति वर्णविषये सामान्यरूपेण चर्चां कुर्मः। इदानीं व्याकरणसन्दर्भे, संस्कृतशिक्षणसन्दर्भे, भाषाशिक्षणसन्दर्भे, पुनश्च पद्धतीनां मूल्याङ्कन पुनश्च परीक्षणसन्दर्भे चर्चा अस्माकं सञ्जाता। इदानीं वयं व्याकरणसन्दर्भे वर्णप्रकरणविषये सामान्यरूपेण चर्चां कुर्मः। यतोहि अयं भागः अत्यन्तं महत्त्वपूर्णः भवति। वर्णः वयं सर्वे जानीमः, वर्णः तु द्विविधः अस्ति, किन्तु वर्णस्य भागः यदा भवति तत्र ते पञ्चप्रकाराः भवन्ति। यथा स्वरः, पुनः कालभेदः, उच्चारणभेदात्, पुनश्च आभ्यन्तर, पुनश्च बाह्यान्तर, एवं प्रकारेण एतस्य पञ्चभागः भवति। स्वरवर्ण इत्युक्ते के भवन्ति, स्वरवर्णमध्ये आगच्छन्ति। स्वरवर्ण अपि भागत्रयम् अस्ति। एकमस्ति उदात्तः, अनुदात्तः, स्वरितः। एवं प्रकारेण स्वरः अपि त्रिषु भागेषु विभक्तः। उदात्ते के वर्णाः सन्ति, अनुदात्ते के वर्णाः सन्ति, स्वरिते के वर्णाः सन्ति, एतेषां विषये भिन्नरूपेण अहं चर्चां करोमि। स्वतन्त्र वीडियो अस्ति, भवन्तः द्रष्टुम् अर्हन्ति तद् वीडियो। पुनश्च कालभेददृष्ट्या अपि भिन्नभिन्न भवति। एकमात्रकालः भवति हर्षस्वरः, दीर्घमात्रकालः भवति दीर्घस्वरः, पुनश्च प्लुतवर्णः त्रिमात्रकालः भवति। उच्चारणस्थानानुगुणमपि शब्द एतेषामपि भागः भवति। दशेषु भागेषु एते विभक्ताः सन्ति। कण्ठवर्णः, तालुवर्णः, मूर्धः, दन्तः, ओष्ठवर्णः, नासिकवर्णः, कण्ठतालुवर्णः, कण्ठोष्ठवर्णः, दन्तोष्ठवर्णः, जिह्वामूलवर्णः, एवं प्रकारेण एतेषामपि वर्णानामपि भागं भवति। अग्रे पुनः अस्ति आभ्यन्तरप्रयत्नः। पञ्च आभ्यन्तरप्रयत्नाः सन्ति, पुनश्च अष्ट बाह्यप्रयत्नाः सन्ति। प्रयत्नः अर्थात् प्रयासः इति वक्तुं शक्नुमः। अतः एते आभ्यन्तरप्रयत्नः पञ्च, पुनश्च बाह्यप्रयत्नः अष्ट सन्ति। अग्रे वयं गच्छामः। इदानीं संस्कृतसाहित्यविषये सामान्यरूपेण चर्चां कुर्मः।
कस्य कपेः कस्य कपेः का कृतिः अस्ति सामान्यरूपेण चर्चां कुर्मः। महाकवि भासस्य सन्दर्भे प्रारम्भिकसमये चर्चा अस्ति। महर्षि भासः 13 नाटकानि एव तेन प्रकाशितानि। येषु अस्ति अभिषेकनाटकं, प्रतिमानाटकं, मध्यम अव्यायोगः, दूतकाव्यं, कर्णधारः, दूतघटोत्कचः, पञ्चरात्रम्, उरुभङ्गः, बालचरितं, तथैव प्रतिज्ञयोगन्धनारायणः, स्वप्नवासवदत्तम्, अभिमारकं, दरिद्रचारुदत्तम्। एवं प्रकारेण भासः 13 नाटकानां प्रकाशनं करोति। अत्र रामायणसन्दर्भात् नाटकद्वयं, यथा अभिषेकनाटकं पुनश्च प्रतिमानाटकं, महाभारतसन्दर्भात् अपि तथैव नाटकानि सन्ति। उदयनमूलकात् नाटकद्वयं, कथा आधारात् अपि नाटकद्वयम्। एतेषां विषये भवन्तः विस्तृतरूपेण ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भासस्य सन्दर्भे प्रत्येकस्य नाटकविषये ज्ञातुं पारयन्ति। कस्मिन् नाटके कः नायकः अस्ति, का नायिका अस्ति इत्यादि विषये भवन्तः ज्ञातुं पारयन्ति। इदानीं वयं पश्यामः कालिदासस्य जीवनचरित्रविषये। कालिदासस्य जीवनचरित्रविषये एका उक्तिः सर्वदा प्रसिद्धा अस्ति, अस्ति कश्चिद् वाग्विशेषः इति। एतत् पदत्रयम् आधारीकृत्य एव कालिदासः स्वस्य रचनां करोति। अस्ति इति पदं व्यवहारं कृत्वा सः कुमारसम्भवस्य रचनां करोति। कुमारसम्भवस्य प्रथम अर्थात् मङ्गलचरणस्य प्रथमवाक्यशब्दः अस्ति अस्ति इति। वाक्यं भवति अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इति। तथैव मेघदूतस्य अपि तथैव रचना भवति। मेघदूते कश्चित् इति पदस्य प्रयोगं करोति। कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः, अत्र कश्चित् शब्दस्य प्रयोगः भवति। पुनश्च रघुवंशे वागार्थविव सम्पृक्तो वागार्थप्रतिपत्तये जगतः पितरौ वन्दे वन्दे पार्वती परमेश्वरौ। एवं प्रकारेण कालिदासस्य अपि कृतयः सन्ति, तेषां विषये चर्चां कुर्मः, किन्तु एतत् सम्पूर्णरूपेण स्थापयन्तु स्मरणे, यतोहि एतस्मात् सन्दर्भात् प्रश्नाः अपि भवन्ति एव। अग्रे पश्यामः, अर्थात् अस्ति पदं व्यवहारं कृत्वा किं काव्यम् अस्ति, अथवा कश्चित् इति पदं व्यवहारं कृत्वा कः काव्यम् अस्ति, एवं प्रकारेण प्रश्नाः भवन्ति एव। अग्रे पश्यामः, कालिदासस्य महाकाव्यद्वयं, खण्डकाव्यद्वयं, नाटकत्रयमेव प्रसिद्धानि सन्ति। महाकाव्ये कुमारसम्भवं पुनश्च रघुवंशः, नाटकसन्दर्भे अभिज्ञानशाकुन्तलं, विक्रम उर्वश्यं पुनश्च मालविकाग्निमित्रं, तथैव खण्डकाव्ये मेघदूतं, ऋतुसंहारः। एवं प्रकारेण 7 नाटकानि प्रसिद्धानि सन्ति। एतेषां विषये अपि स्वतन्त्र वीडियो अस्ति, भवन्तः प्लेलिस्ट् प्रति गत्वा तत्र द्रष्टुम् अर्हन्ति एव। कालिदासस्य प्रथमा कृतिः भवति ऋतुसंहारः, प्रथमा महाकाव्यं भवति कुमारसम्भवः, प्रथमं रूपकम् अर्थात् नाटकं भवति मालविक अग्निमित्रम् इति। कालिदासस्य प्रमुखं भवति अर्थात् प्रसिद्धा कृतिः भवति अभिज्ञानशाकुन्तलं, यत् इदानीम् अपि सर्वत्र विश्वे सर्वासु भाषासु अभिज्ञानशाकुन्तलस्य अनुवादम् अभवत् एव। जयदेवसन्दर्भे जानीमः एव, जयदेवः तस्य कृतिः अस्ति गीतागोविन्दः। गीतागोविन्दे एव तस्य कृतिः भवति, पुनश्च तत्र भक्तिरसस्य एव अधिकाधिकप्रयोगः भवति। जगन्नाथस्य उपासकः आसीत् जयदेवः, पुनश्च तस्य कृते उपाधिः आसीत् भक्तकविः इति। जयदेवस्य गीतागोविन्दे तत्र 12 सर्गाः सन्ति। अग्रे पश्यामः भवभूतिसन्दर्भे। भवभूते अन्यनामपि श्रीकण्ठः इति अपि केचन जनाः वदन्ति। तं जनाः कालिदासेन सह अपि तुलनां कुर्वन्ति। तस्य सामान्यपरिचयः अस्ति। तस्य पितुः नाम किं, पितुः नाम नीलकण्ठः, मातुः नाम जातुकर्णः, भट्टगोपालः तस्य पितामहस्य नाम। भवभूतेः रचनानां विषये सामान्यरूपेण चर्चां कुर्मः। तस्य कृतिः भवति 3 कृतयः एव प्रसिद्धाः सन्ति, मालतीमाधवं, महावीरचरितं पुनश्च उत्तररामचरितम्। एवं प्रकारेण तस्य 3 कृतयः एव प्रसिद्धानि सन्ति। अग्रे अस्ति दण्डी। दण्डी विषये तु वयं जानीमः एव। तस्य जन्मस्थानं भवति काञ्जीवरनगरं, 7मशताब्द्याः कविः आसीत्। पुनश्च नृसिंहब्रह्मणस्य एव सभापण्डितः आसीत्। तस्य रचनात्रयं यद्भवति काव्यादर्शं, दशकुमारचरितं पुनश्च अवन्तिसुन्दरकथा। एवं प्रकारेण 3 प्रसिद्धाः सन्ति। दण्डेः परं बाणभट्टविषये सामान्यरूपेण चर्चां कुर्मः। बाणभट्टस्य गोत्र आसीत् चित्रभानुः, पुनश्च पितामहः आसीत् अर्थपति,
तस्य सभापण्डितः सः आसीत् श्रीहर्षस्य। तस्य कृतित्रयमेव प्रसिद्धम् अस्ति, हर्षचरितं, चण्डीशतकं, कादम्बरी। तस्य श्रेष्ठा कृतिः भवति कादम्बरी एव। अग्रे पुनः पश्यामः भर्तृहरिविषये। भर्तृहरिविषये गतदिने एव स्वतन्त्र वीडियो अहं निर्मितवान्, भवन्तः तदपि विस्तृतरूपेण ज्ञातुं द्रष्टुम् अर्हन्ति। तस्य जन्मस्थानं भवति मालवाप्रदेशस्य धारानगरी, उज्जयिनी मध्ये अस्ति। शतकत्रयं तस्य प्रसिद्धं वर्तते। एकम् अस्ति नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकं, पुनश्च व्याकरणक्षेत्रे वाक्यपदीयम् अपि तस्य महान् कृतिः एव वर्तते। अग्रे पश्यामः श्रीहर्षविषये। श्रीहर्षस्य पितुः नाम श्रीहरिः, पुनश्च मातुः नाम माम्मलदेवी इति अस्ति। पुनः सः काशीराजविजयचन्द्रस्य सभापण्डितः आसीत्। तस्य बहव्यः कृतयः सन्ति, यथा स्यर्थविचारप्रकरणं, पुनश्च विजयप्रशस्ति, खण्डनखण्डखाद्यं, गौडे वीर्षप्रशस्ति, पुनश्च अन्नवर्णम् अर्णववर्णम् इति छन्दप्रशस्ति, शिवशक्तिसिद्धि, नवसाहस, शङ्खचरितचम्पू, नैषधीयचरितं, पुनश्च एते सर्वे भवन्ति श्रीहर्षस्य कृतयः। तस्य कृतिषु नैषधीयचरितं भवति सर्वश्रेष्ठा कृतिः। अग्रे एतद् उक्तिं किञ्चित् वयं सामान्यरूपेण चर्चां कृत्वा अद्यतनकक्षाम् अत्रैव समाप्तं कुर्मः। एषा उक्तिः अत्यन्तप्रसिद्धा अस्ति। एतस्मात् सन्दर्भात् अपि OSSTT मध्ये प्रतिवर्षम् एकः प्रश्नः तु आगच्छति एव। यथा उपमा कालिदासस्य भारवे अर्थगौरवं, दण्डिनः पदलालित्यं, माघे सन्ति त्रयो गुणाः। अर्थात् कालिदासस्य रचनाशैली बहु सम्यक् आसीत्। उपमाशैली, तत्र उपमा अलङ्कारस्य अधिकप्रयोगः भवति, अतः तत्र तस्मै उपमा कालिदास इति वदन्ति। तथैव भारवेः अर्थस्य महत्त्वम् अस्ति, अतः अर्थगौरवं भारवीकृते। दण्डिनः, दण्डेः पदस्य महत्त्वम् अस्ति, दण्डस्य कृते पदलालित्यम् इति तस्य कृते उपाधिः। किन्तु माघस्य सविधे एते त्रयः गुणाः सन्ति, अतः माघस्य कृते माघे सन्ति त्रयः गुणाः इति उक्तिः प्रसिद्धा अस्ति। मित्राणि, एतदेव आसीत् किञ्चित् अस्माकं सामान्यरूपेण सम्पूर्ण पाठ्यक्रमस्य सारांशः। यदि भवन्तः एतत् पूर्णरूपेण दृष्टवन्तः, यदि वीडियो सम्यक् आसीत् तर्हि भवन्तः एतत् वीडियो अन्यैः साकमपि शेर् कर्तुम् अर्हन्ति। विरमामि मित्राणि, पुनः मिलामः अग्रिमदिवसे। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।